नमो नमः। नमो नमः। पूर्वतन पाठे वयं यथा तथा एतद् अंशं ज्ञातवन्तः। इदानीं तस्य पुनः स्मरणं कुर्मः। बाणः यथा गद्यं लिखति तथा अन्यः न लिखति। यथा रविवर्मा चित्रं लिखति तथा अन्यः न लिखति। भवन्तः वाक्यं वदन्ति वा? वदतु। यथा कुम्भकर्णः निद्रां करोति तथा विदिशा करोति। उत्तमम्। यथा माता तथा पुत्री। समीचीनम्। यथा वीणा पादं पठति तथा सहना पठति। समीचीनम्। यथा गीता गायति तथा ब्रह्मा गायति न गायति। उत्तमम्। यथा बीजः भवति तथा अंकुरः भवति। समीचीनम्। यथा अनघा हसति तथा अन्यः न हसति। समीचीनम्। यथा बकासुरः खादति तथा अन्यः न खादति। उत्तमम्। यथा नरेशः चित्रं लिखति तथा रमेशः न लिखति। समीचीनम्। कूपी अस्ति, अस्ति वा कूपी? कूपी अस्ति। जलम् अस्ति? नास्ति। कूप्यां जलं नास्ति। प्रातःकाले कूप्यां जलम् आसीत्। प्रातःकाले जलम् आसीत्। अद्य प्रातःकाले वृष्टिः आसीत्। अद्य प्रातःकाले वृष्टिः आसीत्। प्रातःकाले मन्दिरे पूजा आसीत्। जवाहरलाल नेहरू प्रधानमंत्री आसीत। आसीत। वाक्यं वदन्ति वा भवन्तः? स्वातंत्र संग्राम काले कः कः आसीत्? वदन्तु। स्वातंत्र संग्राम काले गांधीजी आसीत्। समीचीनम्। स्वातंत्र संग्राम काले सुभाष चंद्र बोस आसीत्। उत्तमम्। स्वातंत्र संग्राम काले भगत सिंह आसीत्। समीचीनम्। स्वातंत्र संग्राम काले झांसी रानी लक्ष्मीबाई। उत्तमम्। स्वातंत्र संग्राम काले वल्लभभाई पटेल आसीत्। आसीत्। समीचीनम्। स्वातंत्र संग्राम काले चित्तूर रानी चेन्नम्मा आसीत्। समीचीनम्। स्वातंत्र संग्राम काले लोकमान्य तिलक आसीत्। उत्तमम्। स्वातंत्र संग्राम काले जवाहरलाल नेहरू आसीत्। समीचीनम्। स्वातंत्र संग्राम काले शिवाजी आसीत्। समीचीनम्। आसीत् उपयुज्य कानिचन वाक्यानि वदन्तु। वदतु। कन्याकुमार्यां विवेकानन्दः आसीत्। उत्तमम्। मथुरायां श्रीकृष्णः आसीत्। समीचीनम्। अयोध्यानगरे रामः आसीत्। उत्तमम्। धारानगरे भोजराजः आसीत्। समीचीनम्। उत्पीठिकायां पुस्तकम् आसीत्। समीचीनम्। मदर थेरेसा दयालुः आसीत्। गतसप्ताहे मम भ्रातुः विवाहः आसीत्। समीचीनम्। ह्यः मम गृहे पूजा आसीत्। समीचीनम्। विद्यालये वार्षिकोत्सवः आसीत्। उज्जयिन्यां विक्रमः नाम राजा आसीत्। उत्तमम्। भोजराजः आसीत्। जवाहरलाल नेहरू आसीत्। संग्रामकाले महात्मा गांधीजी आसीत्। संग्राम काले बहु जनाः सैनिकाः आसन्। सैनिकाः आसन्। द्वापरयुगे कौरवाः आसन्। भारते ब्रिटिश जनाः आसन्। आसन् आसीत् आसन्। अहम् एकवचनस्य वाक्यं वदामि, भवन्तः परिवर्तनं कुर्वन्तु। गायकः आसीत्। गायकः आसन्। नायकः आसीत्। नायकः आसन्। कविः आसीत्। कविः आसन्। पण्डितः आसीत्। पण्डितः आसन्। बालिका आसीत्। बालिका आसन्। महिला आसीत्। महिला आसन्। बालकः आसीत्। बालकः आसन्। चित्रकारः आसीत्। चित्रकारः आसन्। नटः आसीत्। नटः आसन्। नटी आसीत्। नट्या आसन्।
इदानीं गणद्वयं कुर्मः. अत्र एकवचने वदन्ति, अत्र बहुवचने परिवर्तनं कुर्वन्ति. अत्र एकवचने वदन्ति, तत्र बहुवचने परिवर्तनं कुर्वन्ति. आरम्भं कुर्मः. अत्र वदन्तु. मर्कटः आसीत्. मर्कटाः आसन्. कविः आसीत्. कवयः आसन्. मूर्खः आसीत्. मूर्खाः आसन्. घटी आसीत्. घटयः आसन्. नर्तकः आसीत्. नर्तकाः आसन्. समीचीनम्. इदानीम् आसन् उपयुज्य वाक्यं वदन्ति वा? वदन्तु. वदतु. फले कीटाः आसन्. समीचीनम्. ह्यः मम गृहे फलानि आसन्. समीचीनम्. वृक्षे फलानि आसन्. उत्तमम्. ह्यः मम गृहे अतिथयः आसन्. समीचीनम्. देवालये बहुजनाः आसन्. उत्तमम्. त्रेतायुगे बहु वानराः आसन्. समीचीनम्. गृहे मम भ्रातरः आसन्. भ्रातरः आसन्. पूर्वं गुरुकुलाः आसन्. गुरुकुलानि आसन्. पूर्वं गुरुकुलानि आसन्. समीचीनम्. जलाशये मीनाः आसन्. उत्तमम्. वृक्षे वानराः आसन्. उत्तमम्. वने मृगाः आसन्. समीचीनम्. इदानीम् एकम् अभ्यासं कुर्मः. गोविन्दः पूर्वं महाधनिकः आसीत्. तस्य गृहे किं किम् आसीत्, कानि कानि आसन् पश्यामः. अत्र लिखितमस्ति, गोविन्दस्य गृहे शुनकः आसीत्. गोविन्दस्य गृहे शुनकः आसीत्. दूरदर्शनम् आसीत्. कारयानम् आसीत्. विदेशीयवटी आसीत्. रजतपात्रम् आसीत्. सुवर्णहारः आसीत्. ग्रन्थालयः आसीत्. धेनुः आसीत्. पूजागृहम् आसीत्. गोविन्दस्य गृहे सेवकाः आसन्. गोविन्दस्य गृहे सेवकाः आसन्. धेनवः आसन्. ग्रन्थाः आसन्. कपाटिकाः आसन्. यन्त्राणि आसन्. पक्षिणः आसन्. कम्बलाः आसन्. पात्राणि आसन्. सङ्गणकानि आसन्. गोविन्दस्य गृहे एतानि सर्वाणि आसन्. पूर्वम् आसन्, इदानीं किमपि नास्ति. सः बहु निर्धनः. सः बालकः आसीत्. सः सैनिकः आसीत्. सा गायिका आसीत्. अहं शिशुः आसम्. अहं मैसूरुनगरे आसम्. अहं गृहिणी अस्मि. अहं युवतिः आसम्. आसम् वाक्यं वदन्ति वा? वदन्तु. अहं गतसप्ताहे मैसूरुनगरे आसम्. उत्तमम्. ह्यः अहं देवालये आसम्. समीचीनम्. ह्यः अहं ग्रन्थालये आसम्. समीचीनम्. परह्यः अहं महाराष्ट्रे आसम्. उत्तमम्. प्रातःकाले अहं गृहे आसम्. समीचीनम्. अहं प्रातःकाले शालायाम् आसम्. समीचीनम्. प्रातःकाले अहं देवालये आसम्. उत्तमम्. गतवर्षे अहम् आपणिकः आसम्. समीचीनम्. इदानीम् एकम् अभ्यासं कुर्मः. अहं वर्तमानकाले वाक्यं वदामि, भवन्तः भूतकाले परिवर्तयन्तु. अहं गायिका अस्मि. अहं गायिका आसम्. एवम्. अहं बालकः अस्मि. अहं बालकः आसम्. अहं चतुरः अस्मि. अहं चतुरः आसम्. अहं
पंडिता अस्मि। अहम् पंडिता आसम्। अहम् लेखकः अस्मि। अहम् लेखकः आसम्। अहम् युवकः अस्मि। अहम् युवकः आसम्। अहम् दुष्टः अस्मि। अहम् दुष्टः आसम्। तम् इदानीम् अन्यम् अभ्यासं कुर्मः। अहम् एकैकम् उद्दिश्य भवती आसीत्, भवान् आसीत् वदामि, भवन्तः अहम् आसम् वदन्तु। भवती चतुरा आसीत्। अहम् चतुरा आसम्। उत्तमम्। भवती बुद्धिमती आसीत्। अहम् बुद्धिमती आसम्। उत्तमम्। भवती सुन्दरी आसीत्। अहम् सुन्दरी आसम्। समीचीनम्। भवती चटुला आसीत्। अहम् चटुला आसम्। उत्तमम्। भवान् शिशुः आसीत्। अहम् शिशुः आसम्। समीचीनम्। भवान् चञ्चलः आसीत्। अहम् चञ्चलः आसम्। उत्तमम्। भवान् स्थूलः आसीत्। अहम् स्थूलः आसम्। समीचीनम्। भवान् नायकः आसीत्। अहम् नायकः आसम्। उत्तमम्। अहम् शिशुः आसम्। वयं शिशवः आस्म। वदन्तु। वयं शिशवः आस्म। अहम् आसम्। वयम् आस्म। अहम् आसम्। वयम् आस्म। अहम् निर्धनः आसम्। वयं निर्धनाः आस्म। अहम् पराधीना आसम्। वयं पराधीनाः आस्म। अहम् दुःखिता आसम्। वयं दुःखिताः आस्म। अहम् निःशक्तः आसम्। वयं निःशक्ताः आस्म। अहम् दुर्बलः आसम्। वयं दुर्बलाः आस्म। समीचीनम्। वयम् आस्म। एकैकः वाक्यं वदन्ति वा? वदतु। वयं मूर्खाः आस्म। उत्तमम्। वयं वानराः आस्म। समीचीनम्। वयं निःशक्ताः आस्म। उत्तमम्। वयं चटुलाः आस्म। समीचीनम्। वयं दुष्टाः आस्म। उत्तमम्। वयं मर्कटाः आस्म। उत्तमम्। महोदय, महती उदरवेदना। उदरवेदना वा? शयनं करोतु, परीक्षां करोमि। अत्र वा? न। अत्र वा? किञ्चित् उपरि। अत्र वा? हा, तत्र। जातम्। उपविशतु। दीर्घं श्वासोच्छ्वासं करोतु। ह्यः उदरवेदना आसीत् वा? न, ह्यः उदरवेदना नासीत्। अहं स्वस्थ एव आसम्। अद्य प्रातः? अद्य प्रातः अपि नासीत्, अपराह्णे प्रारब्धम्। तदा किं कृतवान् भवान्? मम समीपे काश्चन गुलिकाः आसन्, ताः सर्वाः खादितवान्। कति गुलिकाः? पञ्चगुलिकाः, ताः सर्वाः खादितवान्। भवादृशाः मूर्खाः पूर्वमपि अत्र आगताः आसन्। जानातु, वैद्यस्य परामर्शं विना औषधसेवनम् अपायकरम्। पुनः कदापि एवं न करोतु। एतद् औषधं स्वीकरोतु। तथैव भवतु। संस्कृतेन संख्याः कथं वक्तव्याः इति
पूर्वतन पाठेषु वयं ज्ञातवन्तः स्मः। इदानीं तस्य अभ्यासं कुर्मः। एवं एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। यथा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। इदानीं संख्यायाः एकम् अभ्यासं कुर्मः। कङ्कतम् अस्ति। एकं कङ्कतम् अस्ति। कार्यानम्। एकं कार्यानम् अस्ति। पुस्तकम्। एकं पुस्तकम् अस्ति। दन्तकूर्चः। एकः दन्तकूर्चः। सुधाखण्डः। एकः सुधाखण्डः। दण्डः। एकः दण्डः। चमसः। एकः चमसः। पत्रिका। एका पत्रिका। संचिका। एका संचिका। दूरवाणी। एका दूरवाणी। कर्तरी। एका कर्तरी। अंकनी। एका अंकनी। अहं भिन्न भिन्न शब्दान् वदामि। भवन्तः तत्र एकः एकम् एका योजयन्तु। बालकः। एकः बालकः। युवकः। एकः युवकः। दण्डदीपः। एकः दण्डदीपः। बालिका। एका बालिका। मापिका। एका मापिका। लेखनी। एका लेखनी। उपनेत्रम्। एकम् उपनेत्रम्। कङ्कणम्। एकम् कङ्कणम्। मम गृहे एकः बिडालः अस्ति। भवतां गृहे एकः एका एकम् किं किम् अस्ति वदन्तु। गणेशः वदतु। मम गृहे एकं कार्यानम् अस्ति। उत्तमम्। मम गृहे एकं दूरदर्शनम् अस्ति। समीचीनम्। मम गृहे एकं गणकयन्त्रम् अस्ति। मम गृहे एकः शुनकः अस्ति। उत्तमम्। मम गृहे एकः सुवर्णहारः अस्ति। मम गृहे एकः स्यूतः अस्ति। समीचीनम्। मम गृहे एका उत्पीठिका अस्ति। उत्तमम्। पूर्वं रायगढदुर्गम् आसीत्। शिवाजीमहाराजः तस्य पालनं करोति स्म। एका महिला आसीत्। सा प्रतिदिनं क्षीरविक्रयणं करोति स्म। रायगढदुर्गस्य अन्तः आगत्य क्षीरविक्रयणं करोति स्म। तस्याः लघुपुत्रः आसीत्। तं गृहे त्यक्त्वा दुर्गस्य अन्तः आगत्य क्षीरविक्रयणं करोति स्म। प्रतिदिनम् अन्धकारात् पूर्वं क्षीरविक्रयणं समाप्य बहिः आगच्छति स्म। एकस्मिन् दिने सा क्षीरं विक्रयणं कुर्वती आसीत्। तदा विलम्बः जातः। अन्धकारः जातः। यदा महिला क्षीरविक्रयणं समाप्य द्वारसमीपम् आगतवती तदा दुर्गस्य द्वारं पिहितम् आसीत्। सा तद्दृष्ट्वा रक्षकभटम् उक्तवती, कृपया द्वारम् उद्घाटयतु, मम शिशुः गृहे अस्ति। रक्षकभटः द्वारम् उद्घाटयितुं
निराकृतवान्। पुनः सा महिला प्रार्थितवती, रक्षकभटं सा प्रार्थितवती, कृपया उद्घाटयतु, अहं बहिः गच्छामि, गृहे मम लघु शिशुः अस्ति, तस्मै भोजनं दातव्यम् अस्ति, कृपया उद्घाटयतु, भवान् किमर्थं न उद्घाटयति, सा पृष्टवती। रक्षकभटः उक्तवान्, शिवाजी महाराजस्य सूचना अस्ति, अंधकारस्य अनन्तरं द्वारस्य उद्घाटनं न करणीयम् इति। तद् श्रुत्वा सा महिला दिग्भ्रांता जाता, अहम् इदानीं गृहं कथं गच्छामि। सा तत्रैव मार्गस्य अन्वेषणं कृतवती, सर्वत्र अटितवती। एकत्र दुर्गस्य भित्तिः शिथिला आसीत्, सा महिला भित्तिम् आरूढवती। पार्श्वे एकः वृक्षः आसीत्, वृक्षस्य शाखां गृहीत्वा कुल्याम् उत्तीर्य सा कथमपि दुर्गात् बहिः आगतवती। अनन्तरदिने शिवाजी महाराजः एतां वार्तां श्रुतवान्, सः तां महिलाम् आहूतवान्, तां सः पृष्टवान्, भवती कथं गतवती? तदा सा उक्तवती, अहं किमपि न जानामि, तदा मम कर्णयोः केवलं मम शिशोः क्रन्दनं श्रूयते स्म, अहं कथमपि दुर्गात् बहिः गतवती। तश्रुत्वा शिवाजी महाराजः सन्तुष्टः अभवत्, तस्यै महिलायै सः पारितोषकं दत्तवान्। कथायाः अर्थः ज्ञातः? धन्यवादः, नमो नमः।